श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्रीमद् वेंकटाद्वरि कवि विरचिते श्री लक्ष्मी सहस्रे कारुण्य स्तबकः चतुर्थः। भजे भुजंग शैलेश भुजान्तर परिष्क्रियां तनयां दुग्ध जलदेहे दयामिव कृतोदयां। भजे भुजंग शैलेश भुजान्तर परिष्क्रियां तनयां दुग्ध जलदेहे दयामिव कृतोदयाम्। जननि जीवयितुं जगदर्चितं दशमुख प्रमुखैस्त्रिदशारिभिः जनकयज्ञमही जठरे जनिं कृतवती भवती कृपया रमे। अकरुणा करुणा ध्रुवमम्बते क्षितितले भवतीम् अवतार्य या अहह यातु पुरस्थितिवेदनाम् अगमय जगदाति निवृत्तये। अविरत विविधा पराधकारिणी अपि मयि देवि दयां करिष्यसीति। जननि मम भयातुरस्य धैर्यं जनयति वायसदानवापदानम्। राघवस्य हृदयं राघवत् वायसं प्रति न वायसक्रमम्। देवि जानकी दया रसात्वया पादयोजनकृता ध्रुवीकृतम्। अब्धे कन्ये जननि महताम् आगसां जन्मगेहेषु अस्मादृक्षेष्वपि च करुणाम् आददासि ध्रुवं त्वम्। साक्षी तस्मिन् युधि दशमुखे सारसाक्षी व्यपेते यातु स्त्रीणां कबलन विधिं याचमानो हनुमान्। रामस्तिष्ठतु नाम यो न विदयो जिह्रेति निर्हेतुकं सुग्रीवैकविरोधिनम् क्षितिसुते संहृत्य तं वालिनम्। कारुण्याम्बुनिधिस्त्वमेव नियतं क्लृप्तात्मपीडं यतो रक्षस्त्रीनिकरं ररक्षिततमपि आर्द्रागसं वायसम्। गुरुणा प्लवेन करुणात्मना विना हरिणागसोदरि गुणाम्बुदे तव। जननादिरोगमरणादिवेदना वरुणालयस्य तरणायका गतिः। त्वय्येव वायतते कृपा रघुपते देवस्य सत्यं यतो। वैदेही त्वदसन्निधौ भगवता वाली निरागाहतः। निन्ये कापि वदं वधूस्तवतु सान्निधये त्वदङ्गव्यताम्। कुर्वाणोऽपि अविदपतन्न शरणकाको विवेकोजितः। द्विपञ्चग्रीवाण्याचकित समुधञ्जन् निशिचर प्रपञ्च प्रक्षिप्त पवनसुतवाले हुतवहः। यतो जातः शीतस्तमिग भवसन्तापविवशे कृपापूरं स्वैरं किरतु मयि लोक अम्ब भवती। विष्णावुष्णां शुभं शं गतवती विबुधद्वेषिशोषाय रोषात् ऐष्यत्थद्योषिधागशतमपि कृपया शन्तु कामेव नूनम्। दत्ते कन्या जनन्या गुणमिति निपुणं किं वदन्तीं वदन्ति पूर्वं सर्वं सहायाम् उदयम् अकुरुता भोगि शैलेन्द्रकान्ते। अवितुम् इह दया ते देवि मार्गत्य शक्तान् अहमपि शरणार्थी हन्तमज्जन् भवाब्दौ।
घटनमुचितमासीत् आवयोर्दैवयोगात् कलशजलधि कन्ये हातुमे तन्न युक्तम् कार्येषु कारणगुणा नियतं भवन्तीति उक्तिं सताम् अवितताम् अवधारयामः चान्द्रीकला च भवति च पयोधिमद्यात् जाते यदम्बसुदया दयया च शीते आसादी तोन्न सपदेषु गिरीशमुख्येषु आरोढुम् अब्जनिलये शिथिलाभिलाषा नीचे तु मादृशितया रसनिम्नघाते प्राप्तादरा प्रवहतीति अनुरूपमेतत् शौरिश्चकास्ति हृदयेषु शरीरभाजां तस्यापि देवि हृदयं त्वमनुप्रवृष्टा पद्मे तवापि हृदये प्रतते दयेयं तामेव जाग्रदखिलातिशयां श्रयामः नित्यं विश्वं वशयति हरिर्निग्रहानुग्रहाभ्याम् आद्ये शक्तिं विघटयति ते अन्तकारुण्यपूरः ईशन्यूनं तदिह दयितात् ईशितृत्वं भवत्याः तच्छेषत्वं कथमितरता देवि तुल्येऽपि भूमि विहितं जगतं विवेकहानात् अहितं कर्म च नित्यमाचरन्तम् अपयातगुणं हरिप्रिये मा कृपया केवलयैव पालयेताः क्षणमप्यसहास्थितौ जनागः कमितानक्षिमितेति सानुकम्पा अवतारदशासु देवि रूपैः अनुरूपैरनुगाहसे मुकुन्दम् गलति कलितायासे श्वासे कपार्गलिते गले भ्रमति नयने भ्रान्ते स्वान्ते यासुषु चासुषु त्वरयति दया जन्तोरन्तोत्क्रमे भवतीं रमे त्वमपि कृपणत्राणे प्राणेश्वरं च पराङ्मुखम् दुःखाक्रान्तं भवजलनिधिं दुस्तरं योगिवर्यैः पापानां न तरितुमधुना का कथा लोकधात्री एवं उदयति मतस्तावकीम् अब्धिकन्ये धन्ये दृष्ट्वा तदपि करुणां धैर्यमेत्यन्तरात्मा ततोऽपि रिह योगिनस्तव दयाम् अविन्दन्तयाम् अकिञ्चनतयैव ताम् अमृतसोदरी प्राप्नुमः समाधिपटवः श्रमादनुभवन्ति यद्दैवतं तदेव यमुना तटी तरुगण सुखेनान्वभूत् अपार परितापकृद् भवतत् पातपान्धा वयम् प्रपाम् इव सुपावनीं तव कृपाम् उपासीमहि उदञ्चित धनञ्जय प्रभुरुदारहेतिर्यया यया उदिति कन्यके तपनमध्यक शीतताम् कंसारादिप्रये संसाराब्दो भ्रमन्ननाथोऽहम् अम्ब तव साध्वकम्पाम् अनुकम्पान्नावम् अवलम्बे कंसारादिप्रेयसी संसाराब्दो भ्रमन्ननाथोऽहम् अम्ब
तव सात्वकम्पाम् अनुकम्पानावम् अवलम्बे इति श्रीमद्वेङ्कटाद्वरि कवि विरचिते श्री लक्ष्मी सहस्रे कारुण्यस्तबकः चतुर्थः।